चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यशरणे ष्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थष्टुमिहागतैः शिवमहादेवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्जययजेत्युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत्परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावासदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुधा वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरां त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्। तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदम्। सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यसरणे ष्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते। तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थश्चुमिहागते शिवमहादेवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः। योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्च ययजेत्युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयन्त्यर्थवत्। ततः। तं वन्दे भवमव्ययं भवहरं भावार्थदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुधा वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः। तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरं त्वालोच्य योगीश्वरा। यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदम्। सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यशरणे स्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिश स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिश श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते। तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थष्टुमिहागते शिवमः देवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः प्रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः। योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळध्वनिभिः। झल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्च ययजेत्युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावार्थदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुध वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरं त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदं सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यशरणे स्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थ प्रार्थष्टुमिहागतैः शिवमहादेवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः। योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्जययजे युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत्परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावासदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुधा वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरां त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदं सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यसरणे ष्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते। तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थश्चुमिहागतैः शिवमहादेवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः। योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्जययजेत्युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावार्थदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुधा वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरं त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं। परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदम्। सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यसरणे ष्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थष्टुमिहागते शिवमः देवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः प्रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्जययजे युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावात्। पदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुध वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरं त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदं सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यशरणे स्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थष्टुमिहागते शिवमः देवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्च ययजेत्युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम्। इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावार्थदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुध वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरां त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदं सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरे चिदम्बरपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यशरणे ष्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थष्टुमिहागतैः शिवमहा देवेत्युदात्तस्वरैः। विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ते सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः। योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्जययजे युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावार्थदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुधा वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरां त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदम्। सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्। आ आ श्रीकाशीनगरी चिदम्बर। श्रीशैलपुरे श्रीशैलपुण्यस्थले केदारप्रमुखेष्वनन्यसरणे ष्वप्याश्रितो यः पुरा लेभे तत्र न निर्वृतिं स गिरिस स्वर्भोगभाग्योदये सानन्दं निवसेत् सदा स गिरिस श्रीराजराजेश्वरः। यद्वेदान्तविचिन्तितं परमतत्त्वार्थप्रकाशात्मकं सत्यं ज्ञानमनन्तमाद्यममलं ब्रह्मेति सङ्कीर्त्यते तज्ज्योतिर्मयलिङ्गरूपमभव सम्प्रार्थितं योगिभिस्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रातर्थष्टुमिहागतैः शिवमः देवेत्युदात्तस्वरैः विप्रैरन्यजनैः शिवार्चनपरैरभ्यर्च्यते सर्वदा। सायं भक्तजनावनार्थमभवत् मन्मन्त्रमूर्तिं मुदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। भक्ति सिद्धिमभीप्सुभिर्भुवि महाराष्ट्रोद्भवैरौत्तरैः प्रान्ध्रैरन्यप्रदेशं संस्थितजनैः संसेव्यमानो विभुः योऽत्यन्तं तदभीष्टदाननिपुण स्वर्गे यथा कामधुक् तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। प्रत्यूषे प्रतिबोधितः प्रमथराट् गम्भीरघण्टारवैः भीरीकाहळझल्लरीढमढङ्कामृदङ्गध्वनैः यान्यैर्मागधवन्दिभिर्जययजे युच्चैर्वदद्भिः सदा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। पञ्चब्रह्मपरैर्महोपनिषदां तात्पर्यनिर्णायकैः मन्त्रैरीश्वर एक एव निधिवो नान्यत् परं दैवतम् इत्यादृत्यतमीश्वरेश्वरमगाद्योऽनन्तसायी पुरा तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। सानन्दं भवसागरं कथममि तर्तुं समर्था वयं सामेति प्रविचार्य चेतसि बुधायं भावयं त्यर्थतः तं वन्दे भवमव्ययं भवहरं भावार्थदं भावितं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। विष्णुब्रह्मसुरेन्द्रमुख्यविबुध वाञ्छन्ति यस्यद्भुतं मासे मासि महोत्सवं पशुपतेर्द्रष्टुं सकौतूहलाः तं शम्भुं करुणातरङ्गजलधिं कल्याणमूर्तिं कविं तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। को देवस्मरणार्थिनां भुवि नृणां सौख्यानुसन्धायको भूयादित्यखिलामरेष्वपि चिरं त्वालोच्य योगीश्वरा यं त्वेवं कथयन्ति शङ्करमिति प्रातीतिकान्वर्थकास्तं वन्दे परमेश्वरं पशुपतिं श्रीराजराजेश्वरम्। योगीश्वरम्। स्तोत्रं शम्भुगुणानुगुम्भितलसत् रत्नावली भासितं भक्त्या संस्मरताघसङ्घहरणं सर्वार्थसिद्धिप्रदम्। सायं प्रातरिदं पठन्ति सततं ये वै जनाः प्रेमतः ते सर्वे समवाप्नुवन्ति सकलान् कामानिवेन्द्रेप्सितान्। इति राजराजेश्वराष्टकं सम्पूर्णम्।